वस्तुसेवाकरपरिषदः 52तमम् उपवेशनम् अद्य नवदिल्ल्यां वित्तमन्त्रिपदासीना निर्मला सीतारमणः करिष्यति अध्यक्षताम्। वस्तुसेवाकरसम्बद्धेषु विषयेषु विधास्यन्ते अनेके महत्त्वपूर्णाः निर्णयाः। 2000 रूप्यकमुद्रायाः परिवर्तनस्य अद्य अन्तिमं दिनम्। भारतीय रिजर्व बैंकेन अद्य यावत् मुद्रा परिवर्तनार्थम् अग्रे सारिता आसीत् समयसीमा। 2000 मुद्रायाः प्रायः 12,000 कोटि रूप्यकाणि साम्प्रतमपि सन्ति व्यवहारे। केन्द्रीय गृहमन्त्री अमित शाहः उत्तराखण्डे केन्द्रीय क्षेत्रीय परिषदः सम्मेलनस्य करिष्यति अध्यक्षताम्। सम्पर्क विद्युत् नद्याः जलावण्टनं समेत्य सामान्यहितपरकाणि अन्यप्रकरणानि अपि चर्चिष्यन्ते। सिक्किम राज्ये आपदाग्रस्त क्षेत्रेषु साहाय्योद्धारकार्याणि सबलं समाचरन्ति। सहायताम् उद्दिश्य केन्द्रपक्षतः 45 कोटि मुद्रायाः अभिस्वीकृतिः। तत्र क्षतिं समीक्षितुं दलस्यापि संघटनम्। एशिया प्रतियोगितासु भारतं शतपदकार्जननिकटम्। धनुर्वेद स्पर्धायाम् अद्य प्रातः ज्योति सुरेखा वेन्नम स्वर्णपदकम् अदिति स्वामी कांस्यपदकं विजितवत्यौ। अधुना यावत् भारतेन 23 स्वर्णपदकानि समेत्य 97 पदकानि अर्जितानि। अपि च आईसीसी विश्वचषक प्रतियोगितायाम् अद्य स्पर्धाद्वयं खेलिष्यते। बांग्लादेश अफगानिस्तान मध्ये धर्मशाला प्रांगणे भवेत् क्रीडा। दक्षिण अफ्रीका श्रीलंका मध्ये च नवदिल्ल्याम् आयोजयिष्यते द्वितीया स्पर्धा। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। वित्तमन्त्रिपदासीनायाः निर्मला सीतारमणवर्यायाः अध्यक्षतायाम् अद्य नवदिल्ल्यां वस्तुसेवाकरपरिषदः 52तमम् उपवेशनम् आयोजयिष्यते। अत्र उपवेशने वस्तुसेवाकरसम्बद्धेषु विषयेषु अनेके महत्त्वपूर्णाः निर्णयाः विधास्यन्ते। विशेषज्ञानाम् अनुसारम् अत्र उपवेशने स्थूलान्नैः निर्मितेषु उत्पादेषु करदरेषु अल्पतायाः निर्णयं समेत्य अनेकेषु वस्तुसेवासु करदरनिर्णयः भवितुं शक्नोति। इतः पूर्वम् अगस्त मासस्य 2 दिनाङ्के वस्तुसेवाकरपरिषदः मन्त्रणा आयोजिता आसीत्, यत्र अनेकासु वस्तुसेवासु करदरपरः निर्णयः विहितः आसीत्। 2000 रूप्यकमुद्रायाः परिवर्तनस्य अद्य अन्तिमं दिनमस्ति। भारतीय रिजर्व बैंकेन मुद्रा परिवर्तनार्थं समयसीमा अक्टोबर मासस्य 7 दिनाङ्कं यावत् अग्रे सारिता आसीत्। भारतीय रिजर्व बैंकस्य अनुसारं 2000 मुद्रायाः प्रायः 12,000 कोटि रूप्यकाणि साम्प्रतमपि व्यवहारे सन्ति। 2000 मुद्रायाः परिवर्तननिर्णयः अस्मिन् वर्षे एव मे मासस्य 19 दिनाङ्के स्वीकृतः आसीत्। केन्द्रीयः गृहमन्त्री अमित शाहः अद्य उत्तराखण्डस्य यात्राम् उद्दिश्य गमिष्यति। तत्र अमित शाहः मध्यक्षेत्रीय परिषदः 24तमस्य उपवेशनस्य अध्यक्षतां करिष्यति। अत्र उपवेशने ग्रामीणक्षेत्र धनाहरणव्यवस्थायाः दृढीकरणान्तर्जालसम्पर्कं समेत्य सामान्यहितपरकेषु प्रकरणेषु चर्चा भविष्यति। एतदतिरिच्य गृहमन्त्री अमित शाहः उत्तराखण्डे आयोजयिष्यमाणे 49तमे अखिल भारतीयारक्षिविज्ञानसम्मेलने अपि सम्मिलितः भविष्यति। एतस्मिन् सम्मेलने 9 सत्राणि आयोजयिष्यन्ते। सममेव केन्द्रीय गृहमन्त्री अमित शाहः भारतीय जनता पार्टीति दलस्य मुख्यालये नैर्वाचनपराः सज्जताः अवलम्ब्य चर्चां करिष्यति। अत्रान्तरे अमित शाहः पदाधिकारिभिः सह अपि चर्चां करिष्यति। निर्वाचनायोगः राजस्थान, मध्यप्रदेश, छत्तीसगढ़, तेलंगाना, मिजोरम राज्येषु आगामि विधानसभा निर्वाचनानि आलक्ष्य
गतदिने सामान्य आरक्षि व्यय पर्यवेक्षकैः समं सम्मेलनं समाचरितवान्। अत्रावसरे मुख्यः निर्वाचनायुक्तः राजीवकुमारः पर्यवेक्षकान् उक्तवान् यत् ते स्वतन्त्रं निष्पक्षं च निर्वाचनं सुनिश्चेतुं समन्वयनं कार्यं समाचरन्तु। तेन कथितं यत् सर्वेभ्यः समानावसरप्रदानाय कार्यं भवितव्यम्। अत्रान्तरे वरिष्ठ निर्वाचनोपायुक्ताः महानिदेशकाः च पर्यवेक्षकान् ईवीएम मतदातृसूची आदर्शाचार संहिता व्ययविधि प्रावधान सन्निभेषु निर्वाचन संबद्धेषु महत्वपूर्णेषु विषयेषु सूचनां प्रदत्तवान्। अत्रान्तरे प्रायः 80,000 अधिकारिणः विभिन्नेषु सत्रेषु सहभागितां समाचरितवन्तः। ध्येयं यत् भारतीय प्राशासनिक सेवा आरक्षि सेवा राजस्व सेवाः समेत्य अन्य लेखा सेवानाम् अधिकारिणः पर्यवेक्षकत्वेन प्रकल्प्यन्ते। सिक्किम राज्यस्य आपद्ग्रस्तेषु क्षेत्रेषु साहाय्योद्धारकार्यं सजवं प्रचलति। सिक्किमस्य उत्तरभागे चुंगथांग लाचुंग लाचेन क्षेत्रेषु निरुद्धानां नागरिकाणां पर्यटकाणां च सहायतायै सर्वसम्भव सहायता प्रदीयमाना अस्ति। राष्ट्रियापत् प्रतीकारबलस्य अधिकारिणा गुरमिन्दर सिंहेन उक्तं यत् लाचुंग इत्यस्य जलप्लव दुष्प्रभावितेषु क्षेत्रेषु साहाय्याभियानं तीव्रं कर्तुं सैनिकाः सम्प्रेषिताः सन्ति। केन्द्रप्रशासनं सिक्किमस्य स्थितौ अनवरतं दृष्टिः सन्धारयति। केन्द्रप्रशासनेन जलौघग्रस्त सिक्किम राज्याय आपत्साहाय्यरूपेण 45 कोटि रूप्यकाणां राशिप्रदानाय स्वीकृतिः प्रदत्ता अस्ति। अधुना अल्पविरामः, अनन्तरं पुनः मिलामः डीडी न्यूज़ वाहिन्यामेव। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। विरामस्य अनन्तरं पुनः वार्ताः समारभन्ते। प्रधानमन्त्री नरेन्द्र मोदी अक्टोबर मासस्य 13 दिनाङ्के नवदिल्ल्यां G20 समूहस्य संसदीयाध्यक्षाणां शिखरसम्मेलनस्य पार्लियमेंट 20 इत्येतस्य उद्घाटनं करिष्यति। नवमं द्विदिनात्मकं P20 इति शिखरसम्मेलनं द्वारकास्थले नवनिर्मिते इंडिया इंटरनेशनल कन्वेंशन एंड एक्सपो सेंटर इत्यत्र यशोभूमौ आयोजयिष्यते। अवधेयं यत् G20 समूहस्य अन्तर्गतं P20 इत्येषः एकः तादृशः समूहः अस्ति यत्र G20 समूहदेशानां संसदीयाध्यक्षाः सम्मिलिताः सन्ति, यस्य उद्देश्यं वैश्विकशासनव्यवस्थया सांसदानां संयोजनम् अस्ति। मैक्सिको देशे एकस्यां बसयान दुर्घटनायां वेनेजुएला हैती स्थलयोः 16 प्रवासिनः मृत्युमुपगताः। अस्यां दुर्घटनायां प्रायः 27 जनाः व्रणिताः जाताः। एषा दुर्घटना अमेरिका मैक्सिको सीम्नि अभवत्, यत्र प्रवासिनः बसयाने मैक्सिको देशात् निर्गच्छन्ति स्म। चीन देशस्य हांगझू नगरे अनुवर्तमानासु एशिया क्रीडासु भारतीय क्रीडकानाम् उत्कृष्टं प्रदर्शनं प्रवर्तमानम् अस्ति। धनुर्वेद स्पर्धायाम् अद्य प्रातः ज्योति सुरेखा वेन्नम स्वर्ण पदकम्, अदिति स्वामी कांस्य पदकं विजितवत्यौ। अधुना यावत् भारतेन 23 स्वर्णपदकानि समेत्य 97 पदकानि अर्जितानि सन्ति। अद्य भारतीय क्रीडकाः एतासु क्रीडासु 100 पदकानाम् ऐतिहासिकं मानं स्थापयितुं क्रीडाङ्गणे अवतरिष्यन्ति। भारतीय पुरुष क्रिकेट दलम् अन्तिमचक्रे अद्य अफगानिस्तान दलेन सह क्रीडिष्यति। तत्रैव बैडमिंटन, चतुरंग, हॉकी क्रीडाः समेत्य अन्य क्रीडासु अपि भारतीय क्रीडकाः स्वीयं शौर्य प्रदर्शनं करिष्यन्ति। आईसीसी विश्वचषक प्रतियोगितायाम् अद्य स्पर्धाद्वयं खेलिष्यते। प्रथमं बांग्लादेश अफगानिस्तान मध्ये क्रीडा भविष्यति। इयं स्पर्धा धर्मशाला प्रांगणे क्रीडिष्यते। द्वितीया स्पर्धा दक्षिणाफ्रिका श्रीलंका दलयोः मध्ये भविष्यति। एषा स्पर्धा नवदिल्ल्यामेव आयोजयिष्यते। तावत् गतदिने क्रीडिते द्वन्द्वे पाकिस्तानेन नीदरलैंड्स दलम् 81 धावनाङ्कैः पराभूय स्वीयं क्रीडाभियानं समारब्धम् आसीत्।
प्रियाः वीक्षकाः, वार्तावली-कार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य अर्थात् शनिवासरे सायं 6:30 भविष्यति। अस्यैव च पुनः प्रसारणं रविवासरे प्रातः 7:30 करिष्यते। एवेदनो ध्यनिकरणः समेजात। सर्वे भवन्तु सुखिनः इत्येतदेव वचनं भारतीय योग संस्थानस्य अस्ति प्रेरणाधाररूपम्। जनाः सोनेट् हाइकु इत्यादि कवितां स्मरन्ति न वा स्मरन्ति, परन्तु एतेषां कवीनां छन्दो वैविध्ययुक्तानां कवितानां स्मरणं सर्वेषां संस्कृतज्ञानां मुखे वरीवर्ति एव। नमस्ते तपो योगगम्य। नमस्ते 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 नमस्ते। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।